वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां पुरस्तात् सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः द्वितीय पाठं करिष्यामि। इतः प्राक् पूर्वस्मिन् पाठे सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः कश्चन अंशः भवद्भिः अधीतः आसीत्। तत्र सकृद्गतिन्यायसिद्धिः, पुनः प्रसंग विज्ञान न्याय सिद्धि भाष्योक्तरीत्या त्रजादिवत् शास्त्रीय दृष्टान्तेन सकृद्गति न्याय सिद्धि पुनः प्रसंग न्याय सिद्धिस्तु प्रेष्यादि सिद्धान्तेन इति तत्र प्रतिपादितं भवद्भिः ज्ञातं च। अतः अस्मिन् पाठे सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः उत्तरार्धः यः अवशिष्टांशः वर्तते तदुच्यते। अत्र पाठ्यांशाः भवन्ति मुख्याः। सकृद्गतिन्याय पुनः प्रसंग विज्ञान न्याय सिद्धौ कैयटनागेशयोः मतभेदः वर्तते। तदेकं। नागेशद्वारा भाष्य प्रामाण्येन कैयटमत खंडनम, अनंतरं विप्रतिषेध विषयक विचारः, तत्र जातिपक्षे सकल लक्ष्य व्याप्तिः इत्यत्र भाष्ये प्रमाणान्तरम्। अनया रीत्या कैयट मत खंडनाय याः युक्तयः नागेशेन प्रदर्शिताः तत्सर्वम् आहत्य अत्र पाठ्यांशत्वेन स्वीक्रियते। अतः एतत् सर्वम् अस्मिन् पाठे भवतां पुरतः उपस्थापयामि क्रमेण। तत्र पूर्वस्मिन् पाठे यद्भवद्भिः ज्ञातं तत्किञ्चित् स्मारयामि। सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः अयं द्वितीयः पाठः। पूर्वस्मिन् पाठे त्रजादिवत् इति शास्त्रीय दृष्टान्तेन विप्रतिषेध सूत्रस्य नियमार्थत्वे सकृद्गति न्याय सिद्धिः पुनः प्रसंग विज्ञानात् सिद्धमिति न्याय सिद्धिस्तु तुल्यबलयोः एकः प्रेष्यः इति लौकिक दृष्टान्तेन विप्रतिषेध सूत्रस्य विधित्वे इति प्रतिपादितमासीत्। परन्तु कैयटनागेशयोः एतन्न्याय सिद्धौ कश्चन मतभेदो वर्तते। अद्धि कैयटः भाष्यस्थं त्रजादिदृष्टान्तं व्यक्तिपक्षे व्याख्याय सकृद्गतिन्याय सिद्धिः, प्रेष्यदृष्टान्तञ्च जातिपक्षे व्याख्याय क्वचिल्लक्ष्ये चरितार्थयोः द्वयोः शास्त्रयोः सत्प्रतिपक्षन्यायेन कस्याप्यसम्भवात् युगपद उभय अप्रवृत्तो परविद्यर्थं तेन पुनः प्रसंग विज्ञान सिद्धिः इति अभिप्रैति। नागेशस्तु व्यक्तिपक्षे एव शास्त्रं सकलं लक्ष्यं व्याप्नोति, जातिपक्षे तु न इत्यत्र प्रमाणाभावादित्यादि रीत्या कैयटमतं निरस्यति। एतत् सर्वं विस्तरेण अस्मिन् पाठे विचार्यते। तत्रादौ सकृद्गतिन्याय पुनः प्रसंग विज्ञान न्याय विषये कैयटादीनां मतं यद्वर्तते तस्य प्रतिपादनं क्रियते। कैयटादयः भाष्योक्त त्रजादिदृष्टान्तं व्यक्तिपक्षपरतया व्याख्यान्ति, तेन सकृद्गतिन्याय सिद्धिः। तथा हि नूल्तृचौ इत्यनेन नूल्तृचोः प्रत्यययोः धातुमात्राद् विधानेन विनिगमकाभावात्
सर्वव्यक्त्युद्देश्येन तयोः विधानात् एकस्मिन् लक्ष्ये तयोः युगपद् असंभवाच्च पर्यायेण तयोः प्रवृत्तिर्भवति। तथैव व्यक्तिपक्षे प्रतिलक्ष्यं सूत्रावृत्त्या यस्मिन् लक्ष्ये पूर्वपरशास्त्रयोः उपप्लवः भवति तदा द्वयोः शास्त्रयोः युगपत् प्रवृत्त्य संभवात् द्वयोरपि व्यर्थता स्यात्। अतः तयोः तत्र पर्यायेण प्रवृत्तिरङ्गीक्रियते। अस्यामवस्थायां विप्रतिषेधसूत्रं परमेवेति नियमाय भवति, तेन सकृद्गतिन्यायः सिद्ध्यति। एतदितोपि स्पष्टं निरूपयामि। व्यक्तिः पदार्थः इति पक्षे लक्ष्यव्यक्तीनां भिन्नभिन्नतया प्रत्येकं लक्ष्ये तत्तल्लक्ष्यसंस्काराय लक्षणानाम् उपप्लवः नाम आवृत्तिः क्रियते। एवञ्च आवृत्त्या प्रतिलक्ष्यं लक्षणमपि पृथक् पृथक् भवति इत्यर्थः। यदि तल्लक्षणं क्वचिदेकस्मिन् लक्ष्ये न चरितार्थं तदा तद्व्यर्थम्। अनया रीत्या पूर्वपरशास्त्रयोः उपप्लवः एकस्यैव लक्ष्यस्य सिद्धये क्रियते, तदा द्वे अपि शास्त्रे तस्मिन् लक्ष्ये अचरितार्थे अचरितार्थयोः तयोः पर्यायेण द्वयोरपि प्राप्तौ परमेवेति नियमार्थं विप्रतिषेधसूत्रम् इति पूर्वोक्तस्य आशयः व्यक्तिपक्षे। यथा प्रकृते लक्ष्यभेदेन सुपि च इति लक्षणस्य आवृत्त्या भ्यामि परतः वृक्ष शब्दस्य दीर्घः, भ्यसि परतः वृक्ष शब्दस्य दीर्घः इति, एवमेव बहुवचने झल्येत् इत्यस्यापि प्रतिलक्ष्यं सिद्धये आवृत्त्या भ्यसि परतः वृक्ष शब्दस्य एत्वं, सुपि परतः वृक्ष शब्दस्य एत्वम् इति विशिष्य तत्तत्कार्यविधानात् व्यक्तिपक्षे सर्वमपि लक्ष्यं व्याप्नोति शास्त्रम् इति कैयटाभिप्रायः। वृक्षेभ्य इत्यादि लक्ष्य विषयकतया उपप्लुतयोः पूर्वपरयोः सुपि च बहुवचने झल्येत् इत्यनयोः शास्त्रयोः द्वयोरपि चारितार्थ्याभावात् पर्यायेण उभयोरपि प्रवृत्तौ परमेवेति नियमार्थं विप्रतिषेधसूत्रम् इति सकृद्गतिन्यायसिद्धिः। अस्मिन् पक्षे तुल्यबलविरोधे सति परमेवेति नियमकरणात् उपप्लुतस्य पूर्वशास्त्रस्य यस्मिन् लक्ष्ये प्रवृत्तिः तदेव तस्य चारितार्थ्यम्। यत्र तु लक्ष्ये परशास्त्रेण पूर्वशास्त्रस्य बाधः करिष्यते तत्र पूर्वशास्त्रस्य उपप्लवः एव न भवति। अयम् अनुपप्लव एव पूर्वशास्त्रस्य बाधः, तेन पूर्वशास्त्रस्य वैयर्थ्यम् इति शङ्कावकाश एव नास्ति। एवमेव भाष्योक्त प्रेष्य दृष्टान्तं जातिपक्षपरतया व्याख्यान्ति कैयटादयः। जातिः पदार्थः इति पक्षे तु उद्देश्यतावच्छेदक आक्रान्ते क्वचिल्लक्ष्ये चरितार्थयोः द्वयोः शास्त्रयोः सत्प्रतिपक्षन्यायेन युगपद् उभयासंभव रूप विरोधस्थले उभयोरपि अप्राप्तौ परविद्यर्थं विप्रतिषेध सूत्रम् इति पुनः प्रसंग विज्ञान न्याय सिद्धिः। अस्य अयं भावः जातिपक्षे यदि एकस्मिन्नपि लक्ष्ये लक्षणं प्रवृत्तं तर्हि तच्चरितार्थं भवति। तदेव उद्देश्यतावच्छेदक आक्रान्ते इत्यादिना उक्तम्। यदुद्दिश्य विधीयते तत्र उद्देश्ये वर्तमानः धर्मः उद्देश्यतावच्छेदकः इति कथ्यते। यथा सुपि च इति दीर्घः बहुवचने झल्येत् इति एत्वञ्च अदन्ताङ्गमुद्दिश्य विहिते, तेन तत्र उद्देश्यम् अदन्ताङ्गम् उद्देश्यतावच्छेदकञ्च अदन्ताङ्गत्वम् तदाक्रान्तानि लक्ष्याणि
वृक्षाभ्यां वृक्षेभ्य इत्यादीनि। एवंच वृक्षाभ्याम इत्यत्र सुपि च वृक्षेभ्य इत्यत्र बहुवचने झल्येत इत्यनयोः चरितार्थयोः द्वयोः शास्त्रयोः युगपद उभयासंभव रूप विरोध स्थले एतादृश उद्देश्यतावच्छेदक आक्रांते लक्ष्ये वृक्षेषु इत्यत्र सुपि च बहुवचने झल्येत इत्यनयोः उभयोरपि सत्प्रतिपक्ष न्यायेन अप्राप्तिः। कोऽयं सत्प्रतिपक्षः? तदुच्यते सत्प्रतिपक्षो नाम यस्य साध्याभाव साधकः हेत्वन्तरं विद्यते सः हेत्वाभासः इति यावत्। यथा शब्दो नित्यः श्रावणत्वात् शब्दो अनित्यः कार्यत्वात् घटवत् इत्युदाहरणे अनुमिति स्थले शब्दे नित्यत्वं साधयितुं श्रावणत्व रूप हेतुं प्रदर्शयति कश्चित् भ्रान्तः। तत्रैव कश्चिदपरः अभ्रान्तः शब्दे अनित्यत्व साधकं कार्यत्व रूप हेत्वन्तरं प्रदर्शयति। तदा पूर्वोक्तः हेतुः शब्द रूप पक्षे साध्यम अनुमापयितुं न शक्नोति इति सः सत्प्रतिपक्षः। अत्र दृष्टान्ते शब्दः एक एव पक्षः। तत्र यथा एकस्मिन् पक्षे द्वौ हेतु युगपत् साध्यम अनुमापयितुं न प्रभवतः, तथैव तुल्यया रीत्या जातिपक्षे एकस्मिन् लक्ष्ये द्वयोः शास्त्रयोः योगपद्यासंभव रूप विरोधात् कस्यापि प्रवृत्तिर् न भवति। तदा उभयोः अपि अप्रवृत्ति दशायां परशास्त्र विद्यर्थं विप्रतिषेध सूत्रम्। तेन कदाचित् पूर्वशास्त्र प्राप्ति प्रसंगः तदा तदपि प्रवर्तते इति पुनः प्रसंग विज्ञान न्याय सिद्धिः। अनया रीत्या जाति व्यक्ति पक्षभेदेन न्यायद्वय सिद्धिः कैयटादीनां मते। अधुना कैयटादिभिः यदुच्यते तदयुक्तम् इति मनसि निधाय भाष्य प्रमाणं प्रदर्श्य कैयटमतखण्डनाय प्रवर्तते ग्रंथकारः। तत्र एवं कथयति नागेशः, पूर्वोक्तरीत्या कैयटः व्यक्तिपक्षे सकृद्गतिन्यायस्य जातिपक्षे पुनः प्रसंगविज्ञानन्यायस्य च सिद्धिमाह। तत्र अस्माकं विप्रतिपत्तिः। तथा हि व्यक्तिपक्षे शास्त्रं सर्वमपि लक्ष्यं व्याप्नोति, जातिपक्षे तु न इत्यत्रार्थे मानं किमपि नास्ति। यदि व्यक्तिपक्षे एव सकललक्ष्यं व्याप्नोति इत्यर्थः स्यात् तर्हि स्वरूपसूत्रभाष्ये न ब्राह्मणं हन्यात् इति वाक्ये जातिपक्षाश्रयणं भाष्यकारस्य असंगतं स्यात्। तत्र भाष्ये जातिपक्षे सूत्र प्रत्याख्यान प्रकरणे एवं च कृत्वा धर्मशास्त्रं प्रवृत्तं ब्राह्मणो न हन्तव्यः सुरा न पेया इति। ब्राह्मणमात्रं न हन्यते सुरामात्रं च न पीयते। यदि द्रव्यं पदार्थः स्यात् एकं ब्राह्मणम् अहत्वा एकाञ्च सुराम् अपीत्वा अन्यत्र कामचारः स्यात् इत्युक्तं भाष्यकारेण। व्यक्तिपक्षे हनन निषेधस्य सकल ब्राह्मण विषयकत्वं न स्यात्। जाति पदार्थः इति पक्षे तु ब्राह्मण शब्देन जातिर्वाच्या, तस्याश्च हनन क्रिया कर्म असंभवात् निषेधवाक्यस्य वैयर्थ्यं स्यादिति निषेधवाक्यस्य सकल ब्राह्मण व्यक्ति विषयकत्वं फलति। निषेधवाक्यस्य सार्थक्याय सकल ब्राह्मण व्यक्ति विषयकत्वेन तस्य व्याख्यानं क्रियते इत्यर्थः। एवमेव जातिपक्षे अपि सकल लक्ष्य व्याप्तिः भवति इत्यर्थे भाष्ये प्रमाणान्तरमपि अस्ति। यथा जातिपक्षेपि शास्त्रं सकलं लक्ष्यं व्याप्नोति इत्यत्र स्वरूपसूत्रभाष्यस्थं प्रमाणान्तरम् इत्थं प्रदर्शितं। तत्र भाष्यम् इत्थमस्ति, द्रव्याभिधाने सत्याकृतेः असंप्रत्ययः स्यात्
तत्र सर्वद्रव्यगतिः प्राप्नोति गौरनुबन्ध्यो अजोऽग्निशोमियः इति एकः शास्त्रोक्तं कुर्वीत अपरो शास्त्रोक्तम् अशास्त्रोक्ते च क्रियमाणे विगुणं कर्म भवति विगुणे च कर्मणि फलानावाप्तिः इति भाष्योक्तस्य अयमाशयः यत् जातौ पदार्थे अनवयवेन साकल्येन विधिप्रवृत्तेः गौरनुबन्ध्यः इत्यादौ सकलगवानुबन्धना संभवात् कर्मणः वैगुण्यमुक्तम्। द्रव्यवादे च असर्वद्रव्यावगते गौरनुबन्ध्यः इत्यादौ एकः शास्त्रोक्तः अपरः अशास्त्रोक्तः इत्युक्तम्। अनेन इदं फलितं जातिः पदार्थः इति पक्षे गौरनुबन्ध्यः इति वैदिकवाक्ये गोपदेन गोत्वजाति विशिष्टायाः सकलगोव्यक्तेः उपस्थितेः अनुबंधन विधेः अनवयवत्वेन अर्थात साकल्येन प्रवृत्ते सति गोत्वजाति विशिष्ट गोव्यक्त्यानन्त्यात् सकल गोव्यक्तीनाम् अनुबंधनं न संभवतीति गवानुबंधन रूप कर्मणः वैगुण्यात् फल अनवाप्तिरिति अनेन जातिपक्षेपि सकल व्यक्ति विषयकत्वम् आयातम्। ततः भाष्यकारेण द्रव्यवादे व्यक्तिः पदार्थः इति पक्षे गौरनुबन्ध्यः इति वाक्ये एकवचनान्त प्रयोगेण एकस्याः गोव्यक्तेः उपस्थितिर्भवति न तु सकल गोव्यक्तेः। अस्याम् अवस्थायां द्रव्यवादे सकल द्रव्यानवगतौ एकः गौः शास्त्रोक्तः अपरस्तु अशास्त्रोक्तः। अशास्त्रोक्ते च क्रियमाणे विगुणं कर्म भवति विगुणे च कर्मणि फल अनवाप्तिरित्युक्तम्। अनया रीत्या पूर्वोक्त भाष्येण जातिपक्षस्य व्यापकत्वम् अनेन भाष्येण व्यक्तिपक्षस्य अव्यापकत्वं च सिद्धम्। परन्तु कैयटेन व्यक्तिपक्षे एव शास्त्रं सकलं लक्ष्यं व्याप्नोति न तु जातिपक्षे इति वैपरीत्येन यदुक्तं तदस्मात् भाष्यात् अप्रामाणिकमिति मन्तव्यम्। अधुना कैयटादीनां मतखण्डनाय युक्त्यन्तराणि प्रदर्श्यन्ते। तत्र प्रथमा युक्तिः भवति व्यक्तिपक्षे शास्त्रं सर्वमपि लक्ष्यं प्राप्नोति व्याप्नोति इत्यर्थः। जातिपक्षे तु न इति कैयटादीनां प्रतिपादनम् असङ्गतं पूर्वोक्तभाष्य प्रामाण्यात्। तद्भाष्येण जातिपक्षेऽपि शास्त्रस्य सकललक्ष्यव्यापकत्वे सिद्धे क्वचिल्लक्ष्ये द्वयोः शास्त्रयोः युगपत् प्रवृत्तिप्रसङ्गे यौगपद्यासंभवात् कस्याप्यप्रवृत्तौ सूत्रस्य वैयर्थ्यम् आयातं व्यक्तिपक्ष इव। तथा सति अत्रापि पक्षे त्रजादिदृष्टान्तेन पर्यायतापत्तौ विप्रतिषेधसूत्रं नियमार्थमेव भवति। तस्य नियमार्थत्वे सकृद्गतिन्यायसिद्धिः इति फलम्। एवञ्च कैयटादीनां मते पुनः प्रसङ्गविज्ञानन्यायः सुतरां न सिद्ध्यति इति महान् दोषः आपतति। किञ्च कैयटादीनां मते व्यक्तिपक्षे सूत्रवैयर्थ्यं जातिपक्षे सूत्रचारितार्थ्यम् इति यदुक्तं तदप्यसङ्गतमेव विनिगमकाभावात्। यथा तन्मते जातिपक्षे यदि उद्देश्यतावच्छेदकावच्छिन्ने एकस्मिन्नपि लक्ष्ये लक्षणं प्रवृत्तं तर्हि तच्चरितार्थं भवति। तद्वत् व्यक्तिपक्षेऽपि उद्देश्यतावच्छेदकावच्छिन्न अदन्ताङ्गघटितं वृक्षाय इति लक्ष्यव्यक्तिरूप विषयलाभः सुपि च इति सूत्राय उद्देश्यतावच्छेदकावच्छिन्न अदन्ताङ्गघटितं वृक्षेषु इति लक्ष्यव्यक्तिरूप विषयलाभः बहुवचने झल्येत् इति सूत्राय च। अनया रीत्या
भिन्न भिन्न लक्ष्य व्यक्ति विषयतया उभयमपि सूत्रं चरितार्थम्। उभयोरपि अनयोः चरितार्थयोः उद्देश्यतावच्छेदकावच्छिन्ने वृक्षेभ्य इति लक्ष्यव्यक्तौ युगपत् प्राप्त्य विरोधे सति एतद् व्यक्तिविषयकत्वलाभः द्वयोरपि शास्त्रयोः न भविष्यति। अनेन इदं सिद्धं यद् व्यक्तिपक्षेपि सूत्राणाम् उक्तरीत्या चारितार्थ्यात् कैयटानुसारेण व्यक्तिपक्षे सूत्रवैयर्थ्यापादनं कथमपि न संगच्छते। अपि च जातिपक्षे उद्देश्यतावच्छेदक आक्रान्ते क्वचिल्लक्ष्ये लक्षणं प्रवृत्तं तर्हि तच्चरितार्थं भवति इति यदुक्तं कैयटेन तदपि अयुक्तम्। अस्मिन्नपि पक्षे वक्तुं शक्यते यत् तत्सूत्रं तज्जात्याश्रय तद्व्यक्तिविषयकमेव, एतत् व्यक्तिविषयकं न। यथा अदन्तत्वाश्रयः सुपिच इति सूत्रं वृक्षाय इति लक्ष्यव्यक्तये चरितार्थं चेदपि अदन्तत्वाश्रयः सुपिच इति सूत्रं वृक्षेभ्य इति लक्ष्यव्यक्तिदृष्ट्या तु व्यर्थमेव। अस्मिन्नपि पक्षे वक्तुं शक्यते यत् तत्सूत्रं तज्जात्याश्रय तद्व्यक्तिविषयकमेव, एतद्व्यक्तिविषयकं न। यथा अदन्तत्वाश्रयः सुपिच इति सूत्रं वृक्षाय इति लक्ष्यव्यक्तये चरितार्थं चेदपि अदन्तत्वाश्रयः सुपिच इति सूत्रं वृक्षेभ्य इति लक्ष्यव्यक्तिदृष्ट्या तु व्यर्थमेव। यतः एतल्लक्ष्यव्यक्तये यद् बहुवचने झल्येत् इति सूत्रं तस्यापि युगपत् प्राप्त्य यौगपद्यासंभवात् उभयमपि व्यर्थं भवतः। अनेन स्पष्टं यत् कैयटेन व्यक्तिपक्षे सूत्रवैयर्थ्यात् तत्प्रयुक्त पर्यायतापत्तिः प्रदर्शिता, सा तु जातिपक्षेपि आयाति इति पक्षद्वये तेन यत् युक्तिद्वयं प्रदर्शितं तन्मिथो व्यभिचरितम्। अतः तत्र कस्यापि एकस्याः युक्तेः एतत् पक्षिका इयम् इति स्वीकर्तुं विनिगमकं किमपि नास्ति। एवञ्च विनिगमकाभावात् अयमपि पक्षः निराक्रियते। तृतीया युक्तिः, अतः कैयटमते पूर्वोक्तरीत्या द्वयोरपि परिभाषयोः व्यवस्था सम्यक् नास्ति। तस्मात् लक्ष्यानुसारात् क्वचित् शास्त्रीय दृष्टान्ताश्रयणं क्वचित् लौकिक दृष्टान्ताश्रयणमिति भाष्यसम्मत मार्ग एव युक्तः इति अस्मन्मतम्। अधुना कैयटमत प्रदर्शनं कैयटमत खण्डनम् इत्येतद् उभयं निरूपितम्। सम्प्रति विप्रतिषेधे परङ्कार्यम् इति सूत्रस्य मूलभूता परिभाषा इयं खलु। नाम अस्याः परिभाषायाः मूलं विप्रतिषेधे परङ्कार्यम् इति सूत्रं भवति। तस्मात् प्रसङ्गात् विप्रतिषेधे तत्र विप्रतिषेधशब्दः वर्तते। विप्रतिषेधशब्देन कीदृशः विप्रतिषेधः स्वीक्रियते इति प्रसङ्गोपात्तः विचारः अत्र वर्तते। शङ्कासमाधानपुरस्सरं सोदाहरणञ्च अयं विचारः अत्र प्रस्तूयते। नाम विप्रतिषेधे परङ्कार्यम् इत्यत्र विप्रतिषेधशब्देन कीदृशः विप्रतिषेधः अभीष्टः। अत्र प्रश्नः क्रियते, यत्र एकस्य कार्यिणः कार्यद्वयप्रसङ्गः तत्रैव विप्रतिषेधश्चेत्, यत्र चिष्टात् इत्यादौ धातोः शादेशः हेश्च तातङ्गादेशः इति कार्यीभेदात् विप्रतिषेधाभावेन कथं तत्र परबलीयस्त्वम् इति। तत्र उत्तरं, द्वयोः कार्ययोः योगपद्येन असंभव एव विप्रतिषेध शास्त्रोपयोगी।
अर्थात विप्रतिषेधशब्देन न केवलम् एकस्य स्थानिनः कार्यद्वयासंभवरूपः एव स्वीकार्यम् अपि तु कार्यद्वयस्य यौगपद्यासंभवोऽपि स्वीकार्यः। स्पष्टमिदम् इको गुणवृद्धि इति सूत्रे भाष्ये कैयटे। तत्र इत्थं प्रतिपादितम् नावश्यं द्विकार्ययोग एव विप्रतिषेधः किं तर्हि असंभवोऽपि कोऽसावसंभवः इह तावत् वृक्षेभ्यः प्लक्षेभ्यः यदेकस्य स्थानिनः द्वावादेशौ स्यातां मेद्यतिः मेद्यतः द्वयोः स्थानिनोः एकः आदेशः स्यात् इत्येषो असंभवः सत्यन्यस्मिन् असंभवे युक्तो विप्रतिषेधः इति भाष्यम्। द्विकार्य योगत्वाभावे केवलोप्यसंभवो विप्रतिषेधः इति कैयटः तत्र भाष्ये। द्विकार्य योगेप्यसंभव सत्वादाह केवलोपि इति उद्योतकारः। एवञ्च द्विकार्य योगेपि असंभवस्य वृक्षेभ्य इत्यादिकम् उदाहरणं। तत्र वृक्षभ्यस् इत्यवस्थायां सुपि च बहुवचने झल्येत् इत्याभ्यां सूत्राभ्याम् एकस्यैव अकारस्य दीर्घयत्वे इति कार्यद्वयं प्राप्नोति इति द्विकार्य योगासंभवस्य उदाहरणम्। केवलासंभवस्य उदाहरणं शिष्टाद् इत्यादि। तदिदानीं केवलासंभवरूप विप्रतिषेधस्य उदाहरणं शिष्टाद् इत्यादि यदुक्तम् एतद्विषये ग्रन्थकारः वदति शिष्टाद् इत्यादौ तातंक्षाभावयोः युगपत्प्रवृत्तौ स्वनिमित्तान्तर्यासंभवः इति। शिष्टात् इत्यत्र शास् धातोः लोट्लकारे मध्यमपुरुष एकवचन विवक्षायां शासु सि इति जाते सेर्ह्यपिच्च इति सूत्रेण सि स्थाने ह्यादेशे शास् हि इति जाते शाहौ इति सूत्रेण शासः शादेशः तुह्योस्तातंगाशिष्यन्यतरस्याम् इति सूत्रेण हि स्थाने विकल्पेन तातंगादेशश्च प्राप्नुतः। तयोः युगपत् प्रवृत्तौ विधेय निमित्तयोः आनन्तर्यं न संभवति। शाहौ इत्यनेन हि अव्यवहित पूर्वत्व विशिष्टस्य शादेशस्य साधुत्वं बोध्यते। कार्यद्वयस्य युगपत् प्रवृत्तौ शाहौ इति सूत्रबोधितस्य आनन्तर्यस्य असंभवः इति विप्रतिषेधसूत्रेण परस्य बलीयस्त्वं बोध्यते। अत्र मध्ये शंका जायते। हे नाम हि स्थाने तातंगादेशेऽपि स्थानिवद्भावेन तातंगः हि बुद्ध्या स्वनिमित्त आनन्तर्यस्य संभवात् विप्रतिषेधशास्त्र प्रवृत्तौ असंभव रूप बीजाभावः खलु इति चेत् सत्यं, परन्तु तातंगादेश प्रवृत्त्युत्तरमेव स्थानिवद्भावः न तु आदेश प्रवृत्तिकाले इति। तेन तत् प्रवृत्तिकालिक असंभवमादाय विप्रतिषेधशास्त्र प्रवृत्तौ बाधकं नास्ति इति भावः तत्र। अस्य पूर्वोक्तस्य अभिप्रायम् इत्थं निमित्त इति पदं यदि उद्देश्य विशेषणं तर्हि शास् हि इत्यवस्थायां हि निरूपित अव्यवहित पूर्वत्व विशिष्ट शात्वं यद्धि शाहौ इति शास्त्रस्य उद्देश्यतावच्छेदकं तद्विद्यते। एवमेव तातंग विधायक शास्त्रस्य उद्देश्यतावच्छेदक अंगाव्यवहितोत्तरत्व विशिष्ट हि शब्दत्वमपि विद्यते। अनया रीत्या निमित्तस्य उद्देश्येन आनन्तर्य संभवेपि
ग्रंथकारेण निमित्त आनन्तर्यस्य असंभवापादनं कथं कृतम् इति चेत् उच्यते। अत्र निमित्तवाचकपदस्य आवृत्त्या निमित्तपदं विधेयस्यापि विशेषणम् इति स्वीक्रियते। स्वीकृते तु एवं ह्यव्यवहितपूर्वत्वविशिष्टस्य शासः स्थाने ह्यव्यवहितपूर्वत्वविशिष्टः शादेशः भवति इति शाहौ इति सूत्रस्य अर्थः। एवमेव अंगाव्यवहितोत्तरत्वविशिष्टस्य हेः स्थाने अंगाव्यवहितोत्तरत्वविशिष्टः तातं भवति इति तुह्योस्तातं इत्यादि सूत्रार्थः। एतेन तातं शा इत्यनयोः युगपत् प्रवृत्त्या शा तात इति स्थितौ ह्यव्यवहितपूर्वत्वविशिष्टः शा न लभ्यते। धातुरूपांगात् अव्यवहितोत्तर तात न लभ्यते, यतः शा इति न धातुः। यदि स्थानीयोद्भावेन शा इत्यस्मिन् धातुत्वं तातंगी च हित्वम् अतिदिश्येत तर्हि निमित्तस्य विधेयेन आनन्तर्य संभवः वर्तते इति चेत् इदं सम्पद्यमानम् एतादृश आनन्तर्यं यल्लभ्यते तद्धि स्थानिवद्भावेन संभवति न तु ततः प्रागिति। एवञ्च स्थानिवद्भावेन शा इत्यस्मिन् धातुत्वं तातंगी च हित्वं यदि अतिदिश्येतः तर्हि निमित्तस्य विधेयेन आनन्तर्य संभवः वर्तते इति कथ्यते चेदपि इदं सम्पद्यमानम् एतादृश आनन्तर्यं यल्लभ्यते तद् स्थानिवद्भावानन्तरमेव संभवति न तु ततः प्रागिति अभिप्रायः। तेन ग्रन्थकर्तुः स्वनिमित्त आनन्तर्यासंभव इति पदस्य विधेयस्य निमित्तेन आनन्तर्यासंभव इत्याशयः। अधुना केवलासंभव रूप विप्रतिषेधस्य उदाहरणान्तर प्रदर्शनम्। शिष्टात् इति एकं प्रदर्शितम्, अधुना उदाहरणान्तरं प्रदर्श्यते। तत्र ग्रन्थे केवलासंभव रूप विप्रतिषेधस्य उदाहरणानन्तरं प्रियक्रोष्टुनी इति इत्युक्तम्। अत्र इत्थं प्रक्रिया। प्रियः क्रोष्टा यस्य इति विग्रहे समस्तात् प्रियक्रोष्टु इति प्रातिपदिकात् नपुंसकलिङ्गे प्रथमा बहुवचने जस् प्रत्यये प्रियक्रोष्टु जस् इति दशायां जश्शोः सी शी इत्यनेन जसः शी आदेशे शी सर्वनाम स्थानमिति सूत्रेण सर्वनाम स्थान संज्ञायां ततः इकोचि विभक्तौ इति नुमागमे त्रज्वत् क्रोष्ट्रुः इति त्रज्वद्भावे च युगपत् प्राप्तौ नुमं बाधित्वा परत्वात् त्रज्वद्भावः स्यात्। परन्तु वृद्ध्योत्व त्रज्वद्भाव गुणेभ्यो नुम पूर्वविप्रतिषेधेन इति वार्तिकेन पूर्वविप्रतिषेधात् प्रथमं नुम प्रवर्तते। तथा सति प्रियक्रोष्टुन् इति जाते सर्वनाम स्थाने च संबुद्धौ इत्यनेन उपधा दीर्घे प्रियक्रोष्टूनी इति सिद्ध्यति इति पूर्णा प्रक्रिया। अत्र अस्माकं ग्रन्थानुसारेण अपेक्षितः विषयः वर्तते नुमागम त्रज्वद्भावयोः युगपत् प्रवृत्तौ नुमा व्यवधानेन त्रज्वत् सूत्र बोधितस्य विधेय निमित्त आनन्तर्यस्य संभवः इति विप्रतिषेधसत्वात् परव्यवस्था संगच्छते। तेन पूर्वं नुमितु अंगोद्देश्यक त्रज्वद्भावः नैव स्यात्, यतः प्रियक्रोष्टु न इति अंगम नास्ति। यद्यत्र अंगत्वम् अतिदेष्टव्यं तर्हि
यदागमा तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति न्यायेन शक्यते अतिदेष्टुम्। ततः त्रज्वद्भावः कर्तुं शक्यते, परन्तु अयं त्रज्वद्भावः यदागमन्यायप्रवृत्तेः अनन्तरमेव कर्तुं शक्यते। एवमेव पूर्वं यदि त्रज्वद्भावः अकरिष्यत तर्हि स्थानिवद्भावेन प्रियकोष्ठृ इत्यत्र अंगत्वे सिद्धे एव नुमः प्राप्ति स्यात्। अनया रीत्या नुमागम त्रज्वद्भावयोः यौगपद्या संभवः तथा च नुम प्रवृत्तिकालिक असंभवमादाय विप्रतिषेध सूत्र प्रवृत्तिः प्रकृते। एवमेव अन्यदुदाहरणं भवति भिन्दी इति। भिनदु हि इत्यवस्थायां हेः स्थाने धिभावः प्राप्नोति तातंगादेशोऽपि इति। उभयोः एकस्थानि संबन्धस्य असंभवो बोध्यः। यद्यत्र संकेत एकस्मिन् स्थानिनि तयोः क्रमेण प्रवृत्तिरिति धितात् इति वा तात धी इति वा भवतु इति नास्त्यसंभवः इति चेत् तर्हि अंगरूप निमित्त आनन्तर्यस्य तातंगः धीभावस्य वा न संभवति इति असंभवो बोध्यः। तथा च तत्र विप्रतिषेध शास्त्र प्रवृत्तौ नास्ति बाधकम्। एवमेव वारी आम, वारिणाम इत्यत्र वारी आम इत्यत्र इकोची विभक्तौ इति ह्रस्वनद्यापो नुट् इति नुम्नुटोः मध्ये नुटिसति अजादि विभक्त्य व्यवहित पूर्वत्व बाधः, नुमिसति ह्रस्वान्तांग अव्यवहितोत्तरत्व बाधः इति तयोः युगपत् प्रवृत्तौ स्व स्वनिमित्त आनन्तर्या संभवात् विप्रतिषेधः। इष्टानुरोधेन तु क्वचित् पूर्व विप्रतिषेधोपि स्वीक्रियते स्वरितत्व प्रतिज्ञा बलात्। स्वरितेनाधिकारः इत्यनेन स्वरितेन अधिकं कार्यम् इत्यर्थात् पूर्वमेव भवति। तेन सर्वे विप्रतिषेधाः संगृहीताः इति स्वरितेनाधिकार इति सूत्रे भाष्ये। विप्रतिषेध सूत्रस्थ परशब्दस्य इष्टवाचित्वेन तत्संग्रहः इति विप्रतिषेध सूत्र भाष्ये। अनया रीत्या क्वचित् लक्ष्यानुरोधेन परविप्रतिषेधस्तु सिद्ध एव, पूर्व विप्रतिषेधोपि भाष्यकारेण क्वचित् समाहितः तदपि निरूपितम्। अनया रीत्या पाठोऽयं समाप्तः। अधुना भवतां सौकर्याय स्मारणाय च पुनः एकवारं सम्पूर्णस्य पाठस्य संग्रहत्वेन उपस्थापनं करोमि। अस्मिन् पाठे भवद्भिः नागेशमते विप्रतिषेधशास्त्रस्यैव नियमार्थत्वं स्वीकृत्य त्रजादिवत् प्रसंगः इत्यादि शास्त्रीय दृष्टान्तेन शास्त्रद्वयस्यापि पर्यायता सिद्धे परमेवेति नियमात् सकृद्गति न्याय सिद्धिः। एवमेव विप्रतिषेध शास्त्रस्य विधित्व पक्षे तुल्यबलयोः एकः प्रेष्यः इत्यादि लौकिक दृष्टान्तेन एकत्र लक्ष्ये युगपत् प्रवृत्तेः असंभवात् परं भवति विध्यर्थं विप्रतिषेध शास्त्रम्। एवं परप्रवृत्तौ ततः यदि पूर्वस्यापि प्रसंगः तर्हि तदपि भवति इत्येवं रीत्या पुनः प्रसंग न्याय सिद्धिः संक्षेपेण ज्ञात्वा ततः कैयटमते सकृद्गति न्यायस्य पुनः प्रसंग विज्ञान न्यायस्य सिद्धि प्रकारः ज्ञातः। कैयटादयः भाष्योक्त त्रजादि दृष्टान्तं व्यक्तिपक्षपरतया व्याख्यान्ति। तत्पक्षे नाम व्यक्तिपक्षे प्रतिलक्ष्यं सूत्रावृत्त्या यस्मिन् लक्ष्ये पूर्वपरशास्त्रयोः उपप्लवः भवति तदा द्वयोः शास्त्रयोः युगपत् प्रवर्त्य संभवात्
द्वयोरपि व्यर्थता स्यात्। अतः तयोः तत्र पर्यायेण प्रवृत्तिरङ्गीक्रियते। अस्याम् अवस्थायां विप्रतिषेधसूत्रं परमेवेति नियमाय भवति, तेन सकृद्गतिन्यायः सिद्ध्यति। एवमेव भाष्योक्त प्रेष्य दृष्टान्तञ्च जातिपक्षपरतया व्याख्यान्ति कैयटादयः। जातिः पदार्थः इति पक्षे उद्देश्यतावच्छेदक आक्रान्त्ये क्वचिल्लक्ष्ये चरितार्थयोः द्वयोः शास्त्रयोः सत्प्रतिपक्ष न्यायेन युगपद उभयासंभवरूप विरोधस्थले उभयोरपि अप्राप्तौ परविध्यर्थं विप्रतिषेधसूत्रम् इति पुनः प्रसंग विज्ञान न्याय सिद्धिः। एतत् सर्वं भाष्य विरुद्धम्, अतः अयुक्तत्वात् नात्र कैयटादीनां मतम् अस्माभिः स्वीक्रियते। अयुक्ति विषयक विप्रतिपत्तयस्तु विस्तरेण प्रदर्श्य भाष्य प्रामाण्येन खंडिता च भवद्भिः ज्ञाता च। अन्ते च विप्रतिषेध शब्दार्थस्य विवेचनं कृतं। तत्र उदाहरणानि प्रदर्श्य द्विकार्य योगेप्य संभव रूपः एकः केवलासंभव रूपश्च अपरः इति प्रतिपाद्य क्वचिल्लक्ष्यानुरोधेन पूर्व विप्रतिषेधोपि स्वीक्रियते स्वरितत्व प्रतिज्ञया। एतद्धि स्वरितेनाधिकारः इति सूत्रे भाष्ये परशब्दश्च इष्टवाची इति विप्रतिषेध सूत्रे भाष्ये स्पष्टम् इत्येतत् सर्वम् अनया रीत्या समाप्तोऽयं पाठः। शुभमस्तु।